ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र वयम् अलुक् समासप्रकरणे भवामः। अस्मिन् प्रकरणे तत्र अस्माकं सप्तमः पाठः गतपाठः प्रवृत्तः। अद्य अष्टमः पाठः पठनीयः वर्तते। सप्तमे पाठे अस्माभिः क्रमशः एते विषयाः केचन पठिताः। तत्र प्रावृच्छरतकारदिवान् जे इति सूत्रं पठितम्। अस्य सूत्रस्य तत्र क्रमशः उदाहरणानि अपि पठितानि। प्रावृषिचः, शरदिजः, कालेजः, दिविजः इत्यादीनि। ततः विभाषा वर्षक्षरशरवरात् इति सूत्रं पठितम्। अस्य सूत्रस्य क्रमशः वर्षेजः, वर्षजः, क्षरेजः, क्षरजः, शरेजः, शरजः, वरेजः, वरजः इति इमानि उदाहरणानि दृष्टानि। ततः परं सूत्रम् अस्माभिः पठितं घकालतनेषु कालनाम्नः इति। तस्य च अस्माभिः पूर्वाह्णेतरे पूर्वाह्णतरे, पूर्वाह्णेतमे पूर्वाह्णतमे, पूर्वाह्णकाले पूर्वाह्णे काले पूर्वाह्णकाले, पूर्वाह्णेतने पूर्वाह्णतने इति इमानि उदाहरणानि तत्र क्रमशः दृष्टानि। प्रत्युदाहरणेषु अपि विचारः कृतः। अद्य तावत् अग्रिमं सूत्रं वयं पठिष्यामः। अष्टमः च पाठः अयम् अस्माभिः पठ्यते इति च वयं जानीमः। तत्र सूत्रम् अग्रिमम् इत्थं भवति। शयवासवासिष्वकालात् इति अस्ति सूत्रं। सूत्रस्य पदच्छेदः आदौ अस्माभिः द्रष्टव्यः। शयवासवासिषु इति एकं पदं भवति। सप्तमी विभक्तेः बहुवचनान्तं भवति। ततः अकालात् इति पञ्चमी विभक्तेः एकवचनान्तं भवति। समीचीनम्। अतः अत्र वयम् अनुवर्तनं केषां पदानां वर्तते तदेकवारं चिन्तयामः। विभाषा इत्यनुवर्तते सप्तम्याः हलदन्तात् सप्तम्याः संज्ञायाम् इत्यतः सप्तम्याः इत्यनुवर्तते। पुनश्च अलुगुत्तरपदे इति अपि तत्र अनुवर्तते, अधिकारः अस्ति एव। शयवासवासिषु इत्यस्य पदच्छेदः विग्रहः एवं ज्ञातव्यः। शयश्च वासश्च वासी च। शयवासवासिनः, वासी इत्यत्र वासिन् इति मूलशब्दः भवति। अतः शयवासवासिनः तेषु, शयवासवासिनेषु, शयवासवासिषु एवं रीत्या अत्र विग्रहः द्रष्टव्यः। समीचीनम्। अग्रिमम् अस्ति अकालात् इति। न कालात् अकालात् इति नञ्तत्पुरुषसमासः तत्र वर्तते। भवतु, इदानीं व्याख्यातारम् अनुसरामः। किं कथयति व्याख्याता? शयवासवासिन् एतेषु परेषु कालभिन्नात् सप्तम्याः अलुक् स्यात् इत्यर्थः। नाम सूत्रस्य अर्थं कथितवान्। मूले तु सूत्रस्य अर्थः नोक्तः। समीचीनं। नाम परतः अत्र उत्तरपदरूपेण के शब्दाः अपेक्षिताः इति चेत् एते शय
वास वासिन् एते शब्दाः अत्र उत्तरपदत्वेन अपेक्षिताः। अपि च पूर्वपदं कीदृशम् अपेक्षितं? कालभिन्नम् अपेक्षितं, नाम कालवाचकं पूर्वपदं न भवेत् इति। समीचीनम्। अस्तु, तर्हि वयम् इदानीम् एकमेकम् उदाहरणम् अत्र पश्यामः। शय इति शब्दे परतः अकालवाचकात् सप्तम्याः अलुकः उदाहरणं तत्र भवति खेशयः खशयः इति। एतद् तत्र विभाषा इत्यपि अनुवर्तते खलु, विभाषा वर्षक्षरशरवरात्, अतः विकल्पेन एव अत्रापि सप्तम्याः अलुक् भवति इति तत्र ज्ञातव्यं भवतु। आम्, तर्हि खेशयः खशयः, खेशेते, एवं रीत्या तत्र अत्रापि नाम कृदन्तप्रक्रिया आरब्धव्या भवति। कृदन्तेषु या प्रक्रिया आरभ्यते सा प्रक्रिया आरब्धव्या भवति। नाम उपपदसमासप्रक्रिया अत्र आरब्धव्या भवति। उपपदसमासप्रक्रिया तत्र कृदन्तेन सम्बद्धा भवति प्रायशः। अस्तु, तर्हि खेशेते तत्र इत्यस्मिन् अर्थे खे इति सप्तम्यन्तपूर्वपदत्वात् शीङ् शयने इति एकः धातुः वर्तते। कः धातुः? शीङ् शयने इत्यस्मात् सूत्रात् तत्र अच् इति प्रत्ययः भवति, अचोयत् इति। तत् कृदन्तेषु अस्माभिः पठिष्यते। कर्तृर्थे च सः भवति। अतः का स्थितिः जायते? ख ङि शी आ, अचः अ अवशिष्यते। ततः धातोः गुणः भवति ख ङि शे आ, ततः तस्य स्थाने अयादेशः भवति ख ङि शय श अय अ ख क्षय, ख ङि शय, ङि इत्यस्य इ अवशिष्यते। अत्र तदेव गतिकारकोपदानां कृद्भिः सह समासवचनं प्राग्सुबुत्पत्तेः इति परिभाषा इति परिभाषाबलात् अथवा इति न्यायबलात् उपपदमतिङ् इत्यनेन सूत्रेण तत्र समासः उच्यते। अतः ख ङि शय इति अनयोः उभयोः मिथः समासः भवति। समासे सति प्रकृते ङि इति यः वर्तते तस्य नाम समासानन्तरं प्रातिपदिकसंज्ञा सुब्लुकः प्राप्तिः भवति। अतः सुबोधातुप्रातिपदिकयोः इत्यस्य प्राप्तौ सत्यां ततः प्रकृते किमिति चेत् सप्तम्याः अलुक् विधानं क्रियते। केन? शयवासवासिष्वकालात् इत्यनेन सूत्रेण। अतः अत्र विद्यमाना या सप्तमी सा न लुप्यते। अतः तस्याः तथैव श्रवणं भवति। ङि इत्यस्य इ इति अवशिष्यते, इ इति। ततः ख इ अनयोः गुणः भवति खे शय, खेशय इत्यस्मात् तर्हि सुप्रत्ययः सस्यरूपे विसर्गे सति खेशयः इति प्रयोगः सिद्धः भवति। पक्षे खशयः इति भवति, नाम पक्षे अलुक् न भवति, यतः अयम् अलुक् विकल्पेन इति। समीचीनम्। इदानीं वासशब्दे परतः अकालवाचकात् सप्तम्याः विकल्पेन अलुकः उदाहरणं पश्यामः। किं वदति? ग्रामे वासः, ग्रामवासः इति अस्ति खलु। अत्र ग्रामे वसति एवं रीत्या विग्रहः कर्तव्यः भवति। तर्हि तत्र ग्रामे वसति इत्यस्मात् नाम एतादृशे अर्थे ग्राम
ग्रामे इति उपपदे, नाम ग्राम इति अधिकरणे उपपदे, गतसूत्रे गत उदाहरणे एकं परिष्कारं कर्तुम् इच्छामि। तत्र मया अचो यत् इत्यनेन यत् इति प्रत्ययः उक्तः खलु, न, तेन न। अधिकरणे शेतेः इति एकं सूत्रम् अस्माभिः पठिष्यते कृदन्तप्रकरणेषु। तेन तत्र यत् प्रत्ययः अस्ति, अतः तत्र किञ्चित् भवन्तः अवधानं कुर्वन्तु। अधिकरणे शेतेः इत्यनेन सूत्रेण खेशयः खशयः इत्यत्र अच् इति प्रत्ययः भवति। नाम अनयोः अस्मिन् प्रयोगे अच् इति कृत् प्रत्ययः भवतु। पुनः अस्मिन् उदाहरणे प्रविशन्तु। ग्रामे वासी ग्रामवासी इति अस्ति खलु, अत्र तत्र ग्रामे इति नाम सप्तम्यन्ते उपपदे वस निवासार्थपरकाद्धातोः कृत् प्रत्ययः णिनिः इति भवति। सुप्यजातौ णिनिस्ताच्छील्ये इति एकं सूत्रं पठिष्यते कृत्सु। तेन णिनि इति प्रत्ययः भवति। का स्थितिः जायते? ग्राम ङी वस् णिनि। णिनि इत्यस्य इन् अवशिष्यते। वस् इत्यत्र वकारोत्तरवर्ति यः अकारः अस्ति तस्य दीर्घः भवति, आकारः आगच्छति। का स्थितिः जायते? ग्राम ङी वास इन् मेलनेन ग्राम ङि वासिन् इति भवति। गतिकारकोपपदानाम् इत्यादि परिभाषाद्वारा उपपदमतिङ् इत्यनेन सूत्रेण अत्र समासः प्रातिपदिकसंज्ञा सुब्लुक्, सुब्लुकः प्राप्तिः। परन्तु शयवासवासिष्वकालात् इत्यनेन सूत्रेण विकल्पेन अस्याः सप्तम्याः अलुक्। अतः अत्र किं भवति चेत् अलुकि सति सा सप्तमी तथैव तिष्ठति। पुनश्च पूर्वपदमत्र वयं पश्यन्तः स्मः एव, कालवाचकं नास्ति ग्रामे। ग्रामशब्दः कालवाचकः नास्ति, न च गत उदाहरणे ख इति शब्दः कालवाचकः आसीत्। अतः प्रकृते सप्तम्याः विकल्पेन अलुक् भवति। तेन ग्रामे ङि इति गुणः भवति यथा पूर्वं तद्वदेव। ग्रामे वासिन्, ग्रामे वासिन् इत्यस्मात् समस्तपदात् सुप्रत्ययः सौ च इत्यनेन उपधः दीर्घः। ग्रामे वासीन् सु, सोर्लोपः हलङ्ग्यादिना इत्यनेन न लोपः प्रातिपदिकान्तस्य इत्यनेन नकारस्यापि लोपः। ग्रामे वासी इति तत्र प्रयोगः श्रूयते। समीचीनम्। अग्रिमम् उदाहरणं पश्यामः। अग्रिमः शब्दः कः पठितः सूत्रे? शयवासवासि नैव, सत्यं, मया अग्रिमम् उदाहरणं साधितम् अधुना। मध्ये अन्यदपि उदाहरणम्, अन्यः अपि शब्दः पठितः खलु, वास इति शब्दः। चिन्ता नास्ति, भवन्तः इतस्ततः कृत्वा अवगच्छन्तु। मया ग्रामे वासी ग्रामवासी इति आदौ साधितं। भवन्तः द्वितीयं शब्दमादाय अग्रिमम् उदाहरणं तु नाम मध्यस्थं द्वितीयं शब्दमादाय यदुदाहरणं भवति तत्तु सरलमेव अस्ति। तस्य तु भवन्तः स्वयमेव रूपसिद्धिं कर्तुं शक्नुवन्ति। अतः तत्र वास इति शब्दे परतः ग्रामे वासः ग्रामवासः इत्यत्र तु क्लेशः एव न स्यात् इति अहं भावयामि। तत्र ग्रामे वासः यस्य, सः ग्रामे वासः ग्रामवासः। अत्र बहुव्रीहिसमासः आश्रयणीयः। एतावान् एव विशेषः। अन्यानि सर्वाणि अपि कार्याणि यथा ग्रामे वासी इत्यत्र वा खेशयः इत्यत्र वा अस्माभिः कृतानि, तानि सर्वाणि अपि उदाहरणानि अत्र ज्ञातव्यानि। तेषु उदाहरणेषु या प्रक्रिया अस्माभिः आचरिता सा प्रक्रिया ग्रामे वासः ग्रामवासः इत्यत्रापि ज्ञातव्या इत्यर्थः। समीचीनं। ततः इमानि उदाहरणानि सूत्रगतानि इमानि उदाहरणानि भवन्ति।
अग्रे अत्र प्रत्युदाहरणमेकं वदन्नस्ति ग्रन्थकारः। किं कथयति पश्यन्तु। मूले हलदन्तात् इत्येव भूमिशयः, नाम हलदन्तात् सप्तम्याः संज्ञायाम् इति अत्र अनुवर्तते एव इति। तेन भूमिशयः इत्यत्र न भवति, भूमौ शेते। यथा खेशेते, आकाशे यः शयनं करोति सः खेशयः अथवा खशयः। एवमेव भूमौ यः शेते सः भूमिशयः इति भवति। तर्हि प्रकृते तत्र हलदन्तात् इत्यस्य अनुवर्तनात् भूमिशब्दात् या सप्तमी विभक्तिः विधीयते तस्याः सप्तम्याः लुक् अलुक् न भवति, अपि तु लुगेव भवति। कुतः? भूमिशब्दस्य हलन्तत्वं नास्ति, अपि च अदन्तत्वमपि नास्ति। अतः प्रकृते सप्तमी या आयाति अथवा सप्तमी या विधीयते भूमिशब्दात्, अकालवाचकात् भूमिशब्दात् या सप्तमी विधीयते तस्याः सप्तम्याः लुगेव भवति। अतः भूमिशयः इति अन्या सर्वापि प्रक्रिया पूर्ववदेव। अधिकरणे शेते इत्यनेन तत्र अच् प्रत्ययः, ततः समासविधानं, सुब्लुक्, तत्सर्वं पूर्ववत्। भूमिशयः इति तत्र प्रत्युदाहरणम् अस्माभिः ज्ञातव्यं। नाम अस्मिन् उदाहरणे सप्तम्याः लुगेव अस्माभिः ज्ञातव्यः हलदन्तत्वाभावात् भूमिशब्दस्य। समीचीनम्, अस्तु। ततः अग्रे किं कथयति तत् पश्यन्तु। अपो योनियन्मतुषु इति किञ्चन अस्ति वार्तिकम्। वार्तिकस्य पदच्छेदं पश्यन्तु। अपः इति अस्ति। अपः इति पञ्चमी विभक्तेः एकवचनं। कस्य शब्दस्य? अपु इति पकारान्तस्य शब्दस्य, नित्य बहुवचनान्तस्य। एवं खलु? अप् इति शब्दः वरुणवाचकः अथवा जलवाचकः नित्यबहुवचने भवन्ति इति अपि अस्माभिः बहुधा पूर्वं चर्चितं वर्तते। तत्तत् प्रसङ्गे अधुनापि भवतां स्मारणाय उच्यते। तस्य पञ्चमी विभक्तेः एकवचनं भवति। तर्हि बहुवचनान्तं खलु तद्? एकवचनान्ततया अत्र कथं प्रयोगः इति भवन्तः चिन्तयेयुः। अपः इति, अपो इति, अपो अर्थः अपः इति, तत्र सन्धिद्वारा ओकारः श्रूयते, सन्धिकार्यद्वारा ओकारः श्रूयते। परन्तु तर्हि कथम् अपः इति एकवचनान्ततया उपयुज्यते इति चेत्, प्रकृते अप इत्यस्य निर्देशाय अप इति मूलशब्दस्य प्रकृतेः अनुकरणं कृत्वा निर्देशमात्रं विधातुम् अत्र एकवचनं लाघवदृष्ट्या तत्र वार्तिके उक्तं वर्तते। यथा तादृशं प्रकृतिपदानुकरणम् अस्माभिः पूर्वं बहुत्र चर्चितमेव अस्ति खलु। अदसोमात्, अदसः इति प्रयोगः भवति वा अदस् शब्दस्य? कदापि न भवति। तथापि तत्र तस्य शास्त्रगतनिर्देशं विधातुं तस्य मूलप्रकृतेः एव स्वरूपं गृहीत्वा तस्य तत्र पदत्वेन व्यवहारः, एकवचनादिषु अपि व्यवहारः क्रियते। अस्तु, तर्हि अपः इति पञ्चमी विभक्तेः एकवचनं। ततः द्वितीयं पदम् अत्र भवति योनियन्मतुषु इति। योनिश्च यच्च मतुश्च योनि यन्मतवः तेषु योनि यन्मतुषु इति। योनिशब्देन अत्र कः अर्थः गृहीतः इति उदाहरणे स्फुटं भविष्यति। यत् इत्यनेन अत्र यत् इति कश्चन प्रत्ययः विवक्षितः। मत्तु इत्यनेन अत्र अपि अत्र कश्चन प्रत्ययः विवक्षितः, मतुप् इति प्रत्ययः। अस्तु, उदाहरणेषु विषयः स्फुटः भविष्यति।
वार्तिकस्य अर्थः ज्ञातव्यः। अर्थं कथयन् अस्ति व्याख्याता। पश्यन्तु, योनिशब्दे यत्प्रत्यये मतुपि च परे, नाम योनिशब्दः यदा परतः भवति तदा योनि इति शब्दः एव साक्षात्, न तु योनि पर्यायः वा अथवा योनि अर्थसम्बद्धः वा अन्यः कश्चन शब्दः। साक्षात् योनि इति आनुपूर्वीपरः एव शब्दः यदा परतः भवति तदा यत् प्रत्यये, नाम यत् इति प्रत्ययश्च यदा परतः भवति तदा मतुपि च, मतुप् इति प्रत्ययश्च यदा परतः भवति तदा अप् शब्दात्, अप् इति यः शब्दः वर्तते तस्मात्, नाम पूर्वपदमत्र अप् इति अप इत्यस्य एव भविष्यति। उत्तरपदत्वं तु योनि इति शब्दस्य यत् प्रत्ययान्तस्य मतुप् प्रत्ययान्तस्य च शब्दस्य भविष्यति इत्यर्थः। अप् शब्दात् सप्तम्याः अलुक्, सप्तम्याः अत्र अलुक् स्यात् इत्यर्थः। समीचीनं। वार्तिकस्य अर्थः ज्ञातः, तदेव प्रसङ्गवशात् अपि च गतेभ्यः सूत्रेभ्यः तत्र सप्तमी अलुक् नाम अनुवर्तनात् अधिकारादिवशाच्च अयमर्थः वार्तिकस्य आहत्य लभ्यते। अस्तु, इदानीम् एकम् उदाहरणं पश्यामः। सर्वादौ अपशब्दात् तत्र योनिशब्दे परतः उदाहरणं पश्यामः। मूले उक्तम् अप्सु योनिः उत्पत्तिः यस्य सः अप्सु योनिः इति कथयन् अस्ति। योनिः इत्यनेन अत्र उत्पत्तिः इति अर्थः ज्ञातव्यः। अप्सु नाम पश्यन्तु, अप्सु इति बहुवचनेन तत्र व्यवहारः अस्ति, यतः नित्यबहुवचनान्तः एषः शब्दः। अतः अप्सु योनिः इति तत्र विग्रहः अत्र क्रियते। ततः परम् अत्र अलौकिकविग्रहः भवति अप् सुप्, योनिः योनि सु। बहुव्रीहिसमासः भवति अनेकमन्यपदार्थे। तत्र सप्तमीविशेषणे बहुव्रीहौ इति व्यधिकरणबहुव्रीहिः, नाम तज्ज्ञापनात् व्यधिकरणबहुव्रीहिः अत्र भवति। प्रातिपदिकसंज्ञा सुब्लुक्, सुब्लुकः प्राप्तिः इत्यर्थः। योनि इति शब्दात् यः सु इति प्रत्ययः सः तु लुप्यते, तत्र क्लेशो नास्ति। परन्तु अप् इत्यस्मात् शब्दात् विहितः यः सुप् इति सप्तमी बहुवचनान्तः प्रत्ययः सः न लुप्यते। कुतः? अपो योनि यन्मतुषु इति वार्तिकद्वारा तत्र निषेधस्य प्रवृत्तेः। समीचीनम्। आं, तर्हि सः जनः अप्सु योनिः भवति। तर्हि आहत्य अत्र पदं किं निर्मितं भवति? अप्सु योनिः इति। तदेव यस्य उत्पत्तिः जलात् जायते, सः तादृशाः जीवाः बहवः भवन्ति एव। जले एव येषाम् उत्पत्तिः जायते, जलादेव उत्पत्तिः येषां जायते। अतः ते प्राणिनः, ते जीवाः अप्सुयोनयः भवन्ति इति तत्र ज्ञातव्यम्। अभ्योनयः इति न वक्तव्यं। कुतः? सप्तम्याः अलुक् अत्र भवति, अतः। इदानीं द्वितीयः शब्दः कः अस्ति वार्तिके? यत् इति अस्ति। यत् इति अस्ति कश्चन प्रत्ययः। अतः प्रत्ययग्रहणे तदन्ताः ग्राह्याः। अर्थात् उत्तरपदम् अत्र किं भविष्यति? यत् प्रत्ययान्तम् उत्तरपदम् अत्र भविष्यति इत्यर्थः। समीचीनम्। आम्, तर्हि तत्र अत्र कः प्रत्ययः, केन च सः प्रत्ययः विधीयते इत्यादि विषयः सर्वोपि अस्माभिः ज्ञास्यते अचिरात्। व्याख्यानम् अनुसरामः। किं कथयति व्याख्याता? व्याख्याता कथयति
अप्सव्य इति प्रयोगः कः साधनीयः अस्माभिः? अप्सव्य इति कथयति दिगादित्वाद्यत् इति। प्रकृते दिगादित्वात् यत् प्रत्ययः भवति इति। तत्र अप्सुभवः इति विग्रहे अप्सव्यः इति तत्र प्रयोगः सिद्ध्यति। अतः अप्सुभवः इत्यस्मिन् अर्थे अप्सुप् इति सप्तम्यन्तात् दिगादिभ्यो यत् इत्यनेन सूत्रेण तत्र यत् इति प्रत्ययः क्रियते। का स्थितिः जायते? अप्सु यत्, अप् सुप् यत् इति क्रियते। समीचीनं। ततः अप् सुप् यत् इत्यवस्थायाम् अत्र एषः समासस्य विषयः नास्ति इति भवन्तः किञ्चित् बुद्धिं कुर्वन्तु। प्रसङ्गवशात् तद्धितस्य विषयः अत्र उपस्थितः वर्तते, समासः नास्ति अत्र। यथा अत्र अप्सु इत्यस्मात् सप्तम्यन्तात् तद्धितप्रत्ययः यत् इति क्रियते। तद्धिताः च प्रत्ययाः केचन भवन्ति, समासादपि भवन्ति। यतः समासान्ताः सर्वेपि प्रत्ययाः अस्माभिः ये पठिताः ते सर्वेपि तत्र किम् इति कथयामि चेत् समासान्ताः एव भवन्ति। ते समासान्ताः सर्वे प्रत्ययाः तद्धिताः एव भवन्ति इति वक्तव्यं। परन्तु प्रकृते समासप्रसङ्गः नास्ति। प्रकृते अप्सु इति सप्तम्यन्तात् तत्र तद्धितप्रत्ययः भवति दिगादिभ्यो यत् इत्यनेन यत्। का स्थितिः जायते? अप् सुप् यत् इति एतस्य तद्धितान्तत्वात् प्रातिपदिकसंज्ञा भवति कृत्तद्धितसमासाश्च इत्यनेन। प्रातिपदिकसंज्ञया ततः प्रातिपदिकसंज्ञायाः परं सुपः लुक् अत्र प्राप्तः भवति। केन? सुपो धातु प्रातिपदिकयोः इत्यनेन। अतः सुब्लुकि सति नाम सुब्लुकि सति तु अप्सु अप्सव्यः इति न सिद्ध्येत। अतः सुब्लुकि प्राप्ते अत्र अपोयोनियन्मतुषु इत्यनेन वार्तिकेन सप्तम्याः अलुक् विधीयते। नाम सप्तमी न लुप्यते। अतः अप् सुप्, सुपः सु अवशिष्यते, अप्सु य इति स्थितिः भवति। अप्सु य इत्यवस्थायाम् अग्रिमं कार्यं किं तत् पश्यन्तु। व्याख्याता कथयन्नस्ति खलु ओर्गुणः इति सूत्रम् अस्माभिः पूर्वं पठितं वर्तते। तत्र काचित् परिभाषा अपि ज्ञापिता आसीत् इति भवन्तः स्मरेयुः इति अहं विश्वसिमि। भवतु। ओर्गुणः इत्यनेन अप्सु इत्यत्र विद्यमानस्य उ इत्यस्य गुणः भवति। तेन का स्थितिः लभ्यते? अप्सो या। ततः अग्रिमं कार्यं व्याख्याता कथयन्नस्ति पश्यन्तु। वान्तो यिप् प्रत्यये इदमपि सूत्रं पूर्वं पठितमस्ति। एतेन कथयति इत्यवादेशः। एतेन ओकारस्य स्थाने यकारादौ प्रत्यये परतः यकारादिप्रत्ययः कः? यत् इति। यस्य या अवशिष्टः तत्र ओकारस्य स्थाने अवादेशः भवति। तर्हि का स्थितिः जाता? अप्स् अव् य मेलनेन अप्सव्य इति सिद्ध्यति। अप्सव्य तस्मात् सुप्रत्ययः सस्य ऋत्वे विसर्गे सति अप्सव्यः इति प्रयोगः तत्र सिद्ध्यति। अस्यापि उदाहरणं किं? विग्रहः कृतः आसीत् खलु अप्सु भवः अप्सव्यः। अस्यापि उदाहरणस्य अर्थः अयमेव। नाम यः जले उत्पद्यते अथवा जले यः भवति, उत्पद्यते इत्यपि न वक्तव्यं, जले यः भवति तत्र भवः इति खलु उदाहरणम् इति खलु विग्रहः क्रियते। तत्र भवः इत्यस्मिन्नेव अर्थे च तत्र यत् इति प्रत्ययः विधीयते। अतः
अप्सव्यः इति प्रयोगः इत्थं ज्ञातव्यः भवतु। तृतीयः विषयः कः अस्ति वार्तिके इति चेत् मतुषु इत्युक्तं। मत् इति तत्र मत् इत्यनेन मतुप् प्रत्ययः ग्राह्यः इति उक्तमेव। तस्य उदाहरणं किं दीयमानम् अस्ति इति चेत् पश्यन्तु, मूले अप्सुमन्तौ आज्यभागौ इति उदाहरणं तत्र दीयमानं वर्तते। समीचीनम्। अत्रापि तद्धितविषयः एव वर्तते, समासविषयः नास्ति। अप्सुमन्तौ आज्यभागौ अर्थात् तत्र आहुतिदानं क्रियते खलु अस्माभिः यज्ञे, स्वाहा एवं रीत्या किल। तत्र एतादृश आज्यभागः यस्य समर्पणवेलायां यः मन्त्रांशः अस्माभिः उच्चार्यमाणः वर्तते, तस्मिन् मन्त्रांशे अथवा तस्मिन् मन्त्रे अप्सु इति शब्दः आयाति। अतः तन्मन्त्रद्वारा यः आज्यभागः अस्माभिः समर्प्यते, यस्य आज्यभागस्य समर्पणाय यः मन्त्रः प्रयुक्तः, तस्मिन् मन्त्रे यदि अप्सु इति शब्दः पठितः तर्हि तत्र सः आज्यभागः अप्सुमान् भवति। एवं किल। द्विवचने स्तौ आज्यभागौ नाम आहुतित्वेन अग्नौ समर्प्यमाणः कश्चन हविः पदार्थः तौ आज्यभागौ अप्सुमन्तौ भवतः इति। समीचीनम्। एवं रीत्या तस्य अर्थविषये व्याख्याता अपि कथयिष्यति। वयं तावत् एकवारं रूपसिद्धिं कृत्वा आगच्छामः। अस्य अप्सुमन्तौ आज्यभागौ इति उदाहरणम् अस्माकं पुरतः अस्ति। तत्र अप्सु इति यदीयमन्त्रयोः अस्ति। व्याख्याता कथयति अप्सु इति पदं यदीयमन्त्रयोः अस्ति तौ अप्सुमन्तौ इति। नाम एतस्मिन् अर्थे, नाम अप्सुः इति ययोः यदीयमन्त्रयोः इत्यस्य सरलतया भवन्तः एवमपि अर्थम् अवगन्तुं शक्नुवन्ति। ययोः अर्थयोः अस्ति इत्यस्मिन् अर्थे तत्र तद्धितेषु एकं सूत्रं पठिष्यते। तदस्यास्त्यस्मिन् इति मतुपु इत्यनेन सूत्रेण सप्तम्यन्तात् मतुप् प्रत्ययः अत्र भवति। अप् सुप्, सुपः सु अवशिष्यते, अप् सु मत् इति। समीचीनं। यथा बुद्धिः अस्य अस्ति इति बुद्धिमान्, बुद्धिः अनयोः अस्ति इति बुद्धिमन्तौ, तद्वदेव अत्रापि अप्सुः अप्सु इति ययोः मन्त्रयोः, नाम अप्सु इति पदं ययोः मन्त्रयोः अथवा ययोः मन्त्रयोः कः भेदः? एकत्र मया षष्ठी उच्यमाना वर्तते, एकत्र मया सप्तमी उच्यमाना वर्तते। अप्सु इति पदं ययोः मन्त्रयोः षष्ठी, अप्सु इति ययोः मन्त्रयोः इति सप्तमी। यतः तत् अस्य अस्ति, तदस्यास्त्यस्मिन् इति, तद् अस्य अस्ति अथवा अस्मिन् अस्ति इत्यस्मिन् अर्थे तत्र मतुप् इति प्रत्ययः भवति खलु। अतः अस्य षष्ठ्यन्ततया विगृह्यापि मतुप् भवितुमर्हति, सप्तम्यन्ततया विगृह्यापि मतुप् भवितुम् अर्हति। बुद्धिः अस्य अस्ति इति बुद्धिमान्, बुद्धिः अस्मिन् अस्ति इति बुद्धिमान्, एवं रीत्या। तच्च विस्तरेण अस्माभिः तद्धितप्रकरणे पठिष्यते इति मया प्रागुक्तमेव। तदस्यास्त्यस्मिन् इति मतुप् इति सूत्रं तद्धितेषु पठिष्यते। समीचीनं। एवं तर्हि प्रकृते तत्र किं कर्तव्यमिति चेत् मतुप् विहितः अप् सु मत्, मतुपः मत् इति अवशिष्यते। इदानीं तद्धितान्तस्य अस्य प्रातिपदिकसंज्ञा केन? कृत् तद्धितसमासाश्च।
ततः सुपः लुक् प्राप्यते। सुपः लुक् प्राप्तः भवति, परन्तु सः लुक् नापेक्षितः इति कृत्वा अपो योनियन्मतुषु इत्यनेन वार्तिकेन तस्य सुब्लुकः निषेधः क्रियते। समीचीनं। तर्हि किमायातम् इति चेत् अप्सु अप्सु इति तद्वदेव तिष्ठति। अप्सु मत् मूलप्रातिपदिकमत्र सिद्धं भवति अप्सु मत् इति। समीचीनम्। अप्सु मत् इत्यस्य प्रथमाविभक्तेः द्विवचने अप्सुमन्तौ इति प्रयोगः सिद्ध्यति। प्रथमाविभक्तेः एकवचने अप्सुमान् इति भवति। एवं किल? एषा प्रक्रिया अस्माभिः तत्र षड्लिङ्गप्रकरणे पठिता वर्तते। अप्सुमत् शब्दात् पुंलिङ्गे सुप्रत्ययः, ततः अत्र नुमागमः भवति, तत्र उपधा नाम मकारोत्तरवर्ती अकारः अस्ति तस्य दीर्घः भवति, सोर्लोपः भवति, अप्सु मनत तकारस्य संयोगान्तलोपः भवति, अप्सु मन् मकारोत्तरवर्ती अकारः यः अस्ति तस्य दीर्घः भवति, अप्सुमान् इति प्रयोगः एकवचने सिद्ध्यति। द्विवचने तु अप्सु मत् औ तत्र नुमागमः भवति, अप्सुमनत् औ अप्सुमन्तौ इति। एषा सर्वापि प्रक्रिया अस्माभिः शब्दाधिकारप्रकरणे पठ्यते। अस्तु, तर्हि अप्सुमन्तौ इति प्रयोगः एवं रीत्या सिद्ध्यति। प्रकृते तु अत्र तु अस्माभिः अत्र किं कार्यं कृतम्? अस्माकम् अत्र प्रकरणे अत्र मुख्यं कार्यं किं वर्तते इति चेत् तत्र सप्तम्याः अलुक् वार्तिकेन इति। समीचीनं। तदेव व्याख्यातारं पश्यन्तु अधुना। अप्सु इति पदं यदीयमन्त्रयोः अस्ति तौ अप्सुमन्तौ आज्यभागौ इति कर्मविशेषौ इति। नाम कर्मविशेषौ इमौ वर्तेते इति। नाम यज्ञपरं यत् कर्म वर्तते तत्र अनयोः कश्चन विशेषः वर्तते। नाम तत्र तौ आज्यभागौ यौ वर्तते तत्र उपयुज्येते यौ मन्त्रौ तयोः मन्त्रयोः मध्ये अप्सु इति शब्दः अन्तर्भवति इत्यर्थः। समीचीनम्। अतः सः मन्त्रः कीदृशः, तौ मन्त्रौ क्वौ कीदृशौ ययोः मध्ये अप्सु इति शब्दः आयाति, तदर्थं वैदिकं वाङ्मयं द्रष्टव्यम्। अस्तु। ततः एतावान् विचारः अस्मिन् सूत्रे सम्पन्नः। अग्रे वयम् अग्रिमं सूत्रम् अधुना प्रविशन्तः स्मः। अग्रिमं सूत्रं तत्र इत्थं भवति। नेन्सिद्धबध्नातिषु च इति। सूत्रस्य पदच्छेदः अस्ति द्रष्टव्यः। तत्र सूत्रे आहत्य त्रीणि पदानि भवन्ति। प्रथमं पदं भवति न इति, अव्ययमेव निषेधविधायकं। द्वितीयं पदं भवति इंसिद्धबध्नातिषु, इंसिद्धबध्नातिषु इति द्वितीयं पदं भवति। सप्तमीविभक्तेः बहुवचनान्तं भवति। अनयोः गुणः एव सूत्रे दृश्यमानः अस्ति खलु। अनयोः नाम न इत्यस्य पदस्य, इंसिद्धबध्नातिषु इत्यस्य च पदस्य। नेन्सिद्धबध्नातिषु च इति पुनः अग्रे अव्ययं वर्तते। अतः विग्रहं पश्यामः। इंच सिद्धश्च बध्नातिश्च, बन्धधातोः ष्टिपानिर्देशः कृतः वर्तते। बध्नातिश्च, इंसिद्धबध्नातयः, इंसिद्धबध्नातयः तेषु, इंसिद्धबध्नातिषु।
सप्तमी विभक्तेः बहुवचनमित्युक्तमेव, अतः तस्मिन्निति निर्दिष्टे पूर्वस्य इति अस्याः परिभाषायाः अत्र उपस्थितिः भवति। समीचीनं। च इति अव्ययपदं भवति इति वयं जानीमः। हलदन्तात् सप्तम्याः संज्ञायाम् इत्यस्मात् सूत्रात् सप्तम्याः इत्यनुवर्तते, अलूत्तरपदे इत्यस्य च अधिकारः अत्र वर्तते एव। समीचीनम्। अस्तु, अग्रे व्याख्यातारम् अनुसरामः। किं कथयति? नेन् सिद्धबध्नादिषु च चक्रबद्ध इति साक्षात् उदाहरणं कथयति। तर्हि सूत्रार्थः द्रष्टव्यः। मूले सूत्रार्थः कृतः वर्तते, व्याख्यातुः एषा शैली अस्ति। यदि मूले सूत्रार्थः उक्तः भवति तर्हि न कथयति कदाचित्। यदि मूले सूत्रार्थः न उक्तः भवति तदा कथयति। कदाचित् मूले सूत्रार्थः क्लिष्टैः शब्दैः उक्तः वर्तते, अथवा तस्मिन् सूत्रार्थे कश्चन अभिप्रायः स्वकीयः वक्तव्यः, तम् अभिप्रायम् उक्त्वा इतोपि सरलीकृत्य सूत्रार्थः वक्तव्यः इत्येतत् तदापि व्याख्याता कथयति। अतः व्याख्यातुः अपि स्वकीया काचित् शैली वर्तते, व्याख्यानशैली भवतु। आम्, तर्हि तत्र मूले किमुक्तम्? इन्नन्तादिषु, नाम सूत्रे ये त्रयः इन्नादयः पठिताः, के इन्, सिद्ध अपि च बन्धधातुः, अर्थात् बध्नातिषु इत्यनेन श्तिपायः निर्देशः तत्र कृतः वर्तते। समीचीनं। क्रयादिगणे पठ्यते अयं धातुः, बन्ध इति धातुः। अस्तु, तर्हि इन्नन्तादिषु सप्तम्याः अलुक् न, निषेधः आरब्धः अत्र। सप्तम्याः अलुक् न भवति। कुतः? यतः नञ् न इति निषेधविधायकम् अव्ययं सूत्रे एव वर्तते, अतः। समीचीनं। ततः उदाहरणानि अस्माभिः इदानीं क्रमशः द्रष्टव्यानि सन्ति। प्रथमम् उदाहरणं, तर्हि इन्, अत्र इन् कः वर्तते? वस्तुतः इन् अत्र कश्चन प्रत्ययः वर्तते, अतः प्रत्ययग्रहणे तदन्ताः ग्राह्याः। अतः इन्नन्तं पदम् अत्र परतः अपेक्षितं, तदा सप्तम्याः तत्र अलुक् यः प्राप्तः भवति तस्य अलुकः निषेधः एतेन सूत्रेण क्रियते, अन्ततः लुगेव भवति इत्यर्थः। तर्हि किम् उदाहरणं दत्तं? स्थण्डिलशायी इति। कथं विग्रहः? कृदन्तस्य अयं विषयः, अतः कृदन्तत्वादेव अत्र आरम्भः भवति अस्य समस्तपदस्य, समासपदस्य निर्माणस्य। स्थण्डिले शेते इत्यस्ति तत्र विग्रहः। समीचीनं। तत्र न, स्थण्डिले शेते इति अस्य अर्थः वर्तते। कस्य? स्थण्डिलशायी इत्यस्य। ततः स्थण्डिले शेते एतादृशं, नाम स्थण्डिलशब्देन अत्र भूमिः ग्राह्या, नाम स्थण्डिले शयनं कर्तव्यम् इति एतादृशं व्रतं यस्य वर्तते सः भवति स्थण्डिलशायी इति। अतः प्रकृते तत्र स्थण्डिल ङि, नाम सप्तम्यन्ते उपपदे शी इति धातोः तत्र णिनि प्रत्ययः भवति, कृदन्तप्रत्ययः। सः अस्माभिः अग्रे कृदन्तेषु पठिष्यते। का स्थितिः जाता? स्थण्डिल ङि शी णिनि, णिनि इत्यस्य इन् अवशिष्यते। णिनि इति णित् प्रत्ययः वर्तते इति कृत्वा तत्र शी इति धातुः अस्ति अजन्तः, नाम अच् तस्य अन्ते वर्तते। अच् नाम स्वरः, ई इति।
तस्य अजन्तस्य अचोण्यणिति इत्यनेन सूत्रेण वृद्धिः भवति। ई स्थाने ऐ इति आगच्छति। का स्थितिः जाता? स्थण्डिल ङि शै इन् ऐकारस्य आयादेशः भवति। स्थण्डिल ङि श आय इन्। का स्थितिः जाता? स्थण्डिल ङि शायिन् इति आहत्य स्थितिः सम्पन्ना। समीचीनम्। अतः प्रकृते इदानीम् अत्र सप्तम्याः अलुक् प्राप्तः भवति। एवं खलु? केन? तत्पुरुषे कृतिबहुलम् इति अस्माभिः सूत्रं पठितं खलु? परन्तु अत्र समासादिकं पूर्वं तत्सर्वं भवतां स्पष्टं स्यात् इति अहं भावयामि। स्थण्डिल ङि शायिन् इत्यवस्थायां तदेव गतिकारकोपदानाम् इति परिभाषाबलात् उपपदमतिङ् इत्यनेन समासः प्रातिपदिकसंज्ञा सुब्लुक्। सुब्लुकः प्राप्तौ सत्यां तत्र तत्पुरुषे कृतिबहुलं आदौ तु यदि प्रक्रियाक्रमेण गच्छामः तर्हि सर्वादौ तु अत्र सुपोधातुप्रातिपदिकयोः इत्यनेन सुब्लुकः प्राप्यते। परन्तु तं सुब्लुकं प्रबाध्य तत्पुरुषे कृतिबहुलम् इति यत् सूत्रम् अस्माभिः पठितं तेन सूत्रेण सुब्लुकः बाधः क्रियते, अर्थात् अलुक् प्राप्तः भवति। परन्तु अलुगपि नापेक्षितः, अतः तत्पुरुषे कृतिबहुलम् इति अलुकः अपि बाधाय इदं सूत्रम् आरब्धं। किं? नेन् सिद्धबध्नातिषु च इत्यनेन सूत्रेण तत्पुरुषे कृतिबहुलम् इत्यस्यापि बाधः भवति, अर्थात् अलुक् अत्र न भवति, अपि तु लुगेव भवति। नेन् सिद्धबध्नातिषु च इत्यनेन यदा तत्पुरुषे कृतिबहुलम् इत्यस्य सूत्रस्य बाधः कृतः तदा सुब्लुक् अत्र सावकाशः, सुब्लुक् अत्र प्रवर्तते एव। समीचीनम्। अतः सुब्लुकि सति तत्र स्थण्डिल ङि इति सप्तम्याः लुकि सति स्थण्डिल शायिन् इति तत्र शब्दस्य प्रथमाविभक्तेः एकवचने स्थण्डिल शायि इति प्रयोगः भवति इत्यर्थः। समीचीनम्। अतः इन्नन्ते परतः सप्तम्याः अलुकः निषेधस्य इदं प्रथमम् उदाहरणं स्थण्डिलशायी। एतेषाम् उदाहरणानाम् अस्य उदाहरणस्य तत्र व्याख्यात्रा अविशेषात् व्याख्यानं न कृतं वर्तते, व्युत्पत्तिः न दर्शिता वर्तते, अन्यत्र तु कदाचित् वदेत्। अस्तु, अग्रिमः शब्दः कः वर्तते चेत् अग्रिमः शब्दः सूत्रे वर्तते बद्ध इति। नैव सिद्ध इति। इन् सिद्ध इति शब्दः। इदानीं सिद्धशब्दे परतः सप्तम्याः अलुकः निषेधः अस्माभिः द्रष्टव्यः अस्ति। आम्, तत्र उदाहरणमस्ति साङ्काश्यसिद्धः इति। तत्र जनकस्य यः अग्रजः वर्तते, कः? कुशध्वजः इति ऐतिह्यम् अत्र वर्तते, इतिहासः द्रष्टव्यः भवति। कुशध्वजस्य राजधानी या वर्तते सा उच्यते साङ्काश्यम् इति, अथवा साङ्काश्यः इति। तस्य नगरस्य वा किमपि नाम स्यात्, राजधान्याः नाम साङ्काश्य इति। तस्यां राजधान्यां साङ्काश्याख्यायां साङ्काश्य इति नाम्ना व्यवह्रियते या राजधानी, तस्यां राजधान्यां यः साध्यते अथवा यः सिद्धः भवति सः कश्चन अपि पदार्थः साङ्काश्यसिद्धः इति तत्र वचनेन व्यवह्रियते, इति समस्तपदेन व्यवह्रियते। अतः अत्र साङ्काश्ये सिद्धः इति विग्रहः क्रियते। तत्र सप्तमी तत्पुरुषसमासः भवति। सप्तमी शौण्डैः इति योगविभागेन तत्र सप्तमी समासः वक्तुं शक्यते। प्रातिपदिकसंज्ञा सुब्लुक्। सुब्लुकि सति अत्र प्रकृते
प्रकृते अपि सुब्लुकः निषेधः तत्पुरुषे कृतिबहुलम् इति उपतिष्ठते। कुतः तत्पुरुषः वर्तते? यथा गत उदाहरणे स्थण्डिल शायी इत्यत्र उपपद तत्पुरुषः आसीत्, एवमेव अत्र सप्तमी तत्पुरुषः वर्तते। किञ्च कृदन्तशब्दः अपि परतः वर्तते। कः सः? सिद्धशब्दः। सिद्धशब्दः शिधुगत्याम् इति धातोः क्तप्रत्ययविधानात् सिद्ध्यति। एवं किल? एवं तर्हि प्रकृते अपि तत्पुरुषे कृतिबहुलम् इत्यनेन सूत्रेण सप्तम्याः अलुक् प्राप्तः भवति। परन्तु सः अलुक् नेष्टः इति कृत्वा नेन् सिद्ध इत्यादिना सूत्रेण सिद्धशब्दे परतः सप्तम्याः अलुक् न भवति, अपि तु लुगेव भवति। अतः तत्र क्षन्तव्यः, किम् इदमुदाहरणं? साङ्काश्य सिद्ध इति शब्दः, इति समस्तशब्दः सिद्ध्यति। ततः सुप्रत्ययः सस्य रूपे विसर्गे सति साङ्काश्यसिद्धः इति तत्र उदाहरणं सिद्धं भवति। समीचीनम्। इति तु द्वितीयम् उदाहरणम्। इदानीं तृतीये उदाहरणे वयं दृष्टिं करिष्यामः। तृतीयम् उदाहरणं तत्र भवति चक्रबद्धः इति। समीचीनं। तत्र बद्ध इत्यत्र बन्धधातुः प्रयुक्तः वर्तते। बन्धधातोः क्तप्रत्यये सति बद्धः इति प्रयोगः सिद्धः भवति। बन्धधातौ विद्यमानः यः नकारः वर्तते तस्य अनिदितां हलुपदाया लोपः इत्यनेन सूत्रेण लोपः भवति। अतः बध् क्ता। ततः अग्रे अत्र तदेव धत्व ष्टुत्व इत्यादि ढत्व लोपादिकञ्च कृत्वा ढत्वं तु न भवति प्रायः, झषस्तोर्धोधः इत्यादीनां सूत्राणां प्रवृत्या बद्ध इति शब्दः सिद्धः भवति। बद्ध इत्यस्य शब्दस्य रूपं सिद्धं भवति। कथं तत्र बद्धशब्दस्य रूपसिद्धिः कर्तुं शक्यते? प्रकृते आदौ क्रमेण गच्छामः। विग्रहः कथं? चक्रे बद्धः इत्येवं विग्रहः कर्तव्यः। अत्रापि चक्रङि बद्धसु इति अलौकिकविग्रहः। सप्तमी समासः, सप्तमी तत्पुरुषः अत्रापि सप्तमी शौण्डैः इति योगविभागेन वक्तव्यः। समीचीनम्। अत्र बद्ध यत् पदं वर्तते तस्य कृदन्तत्वं वर्तते एव। कथं कृदन्तत्वं? बन्धधातोः क्तप्रत्ययः क्रियते। समीचीनं। का स्थितिः जायते? बन्धता। ततः अनिदिताम् इत्यनेन मया उक्तमेव, तस्य अनुनासिकलोपः भवति। का स्थितिः जायते? बध्ता। ततः झषस्ततोर्धोधः इत्यनेन सूत्रेण तकारस्य धकारः भवति। बधत्ता इति भवति। एवं खलु? ततः नाम तद् तकारस्य स्थाने धकारः भवति खलु? नैव। नाम झषस्ततोर्धोधः नाम क्तप्रत्ययस्य तकारः यः वर्तते तस्य स्थाने धकारः भवति। तर्हि का स्थितिः जायते? बध्धा। ततः झलाञ्जश्झि एवं किल? तेन पूर्वधकारस्य जष्ट्वं विधाय दकारः भवति। बद्ध, यथा सुदुध सुध्युपास्य इत्यत्र तद्वदेव। अतः बद्ध बद्ध इति सिद्ध्यति। अतः अत्र तत्पुरुषे कृतिबहुलं नाम कृदन्तशब्दः एव अयं। कः? बद्ध इति। तत्पुरुषे कृतिबहुलम् इत्यनेन सूत्रेण चक्रङि इत्यत्र या सप्तमी वर्तते तस्याः सप्तम्याः अलुक् प्राप्तः सुपोधातुप्रातिपदिकयोः इति सूत्रं प्रबाध्य। परन्तु सः अयम् अलुक् अत्र नापेक्षितः इति कृत्वा तत्र किं क्रियते इति चेत् नेन् सिद्धबध्नातिषु नाम अत्र बध्नातिः परतः वर्तते। बध्नाति बन्धधातोः क्तान्तप्रत्ययः परतः क्तान्तं पदं परतः वर्तते। अतः अलुक् न भवति, अपि तु लुगेव भवति। अतः किं तत्र सिद्ध्यति इति चेत् चक्रबद्धः। चक्रबद्ध इत्यस्मात् सुप्रत्ययः सस्य ऋत्वे विसर्गे सति चक्रबद्धः इति प्रयोगः सिद्धः भवति इत्यर्थः। समीचीनम्। अस्तु। इति किं कथयन्नस्ति व्याख्यातारं पश्यन्तु।
चक्रबद्ध इति साधनं कृता इति क्तान्तेन सप्तम्यन्तस्य समासः ओह् एतेन तत्र सप्तमीसमासस्य कश्चन अन्यः उपायः सूच्यमानः वर्तते। साधनं कृता किं भोः एतत् साधनं कृता अस्माभिः तु एतावता न पठितं समग्रं समासप्रकरणं पठितं व्याख्यानमपि पठितं मूले अपि इदं नोक्तं किं साधनं कृता इति चेत् तदर्थं भवन्तः कृत्यैरधिकार्थवचने इति सूत्रे महाभाष्ये यदि पठन्ति तर्हि तत्र एकं वार्तिकं लभ्यते किं साधनं कृतेति वा पादहारकाद्यर्थं तेन वार्तिकेन कथयन्नस्ति अत्र तस्मिन् भाष्ये इदं वार्तिकं वर्तते तत्र साधनम् इत्यनेन कारकं गृह्यते साधनम् इति शब्दः तत्र प्राचीनानां तत्र कारकस्य कृते काचित् संज्ञा उच्यते या भाष्यकारेण तत्र व्यवहृता वर्तते साधनं कृता नाम साधनं कृता कृदन्तेन सह समस्यते अतः अत्रापि चक्रे बद्धः इत्यत्र चक्रे इति किम् अत्र किं कारकं वर्तते इति चेत् अधिकरणकारकं वर्तते अतः अधिकरणकारकत्वेन अथवा अधिकरणम् इति साधनत्वेन साधनं नाम कारकम् अधिकरणकारकत्वेन अस्य कारकस्य तत्र कृता नाम कृदन्तेन सह समासः अत्र वक्तुं शक्यते इति व्याख्याता कथयन्नस्ति साधनं कृता इति समग्रं वार्तिकं तद् कथं साधनं कृतेति वा पादहारकाद्यर्थं नाम पादहारक इत्यादीनां प्रयोगाणां कृते तत्र वार्तिकम् आरब्धं वर्तते तेन अत्रापि सिद्धिः भवितुम् अर्हति इति कथयन् अस्ति परन्तु इदं वचनं यदि एतेन कथनीयं तर्हि इदं वचनं क्वथ्यम् इत्यपि किञ्चित् तत्र वक्तव्यं खलु एवं यदि यतः पूर्वम् एतावता समासप्रकरणे तु सर्वत्रापि साधनं कृता साधनं कृतेति वा पादहारकाद्यर्थम् इति वार्तिकं न क्वापि आगतम् अतः यदि भवता अत्र उच्यमानम् अस्ति तर्हि किञ्चित् तस्य सन्दर्भः दातव्यः तथापि मया भवतां श्रोतॄणां तत्र सारल्यार्थं सौकर्यार्थं भाष्ये एतस्य वार्तिकस्य मम कदाचित् पठितः विषयः स्मरणे आसीत् अतः तत्र दृष्ट्वा सम्यक्तया सूत्रादिकमपि उक्तम् अतः कृत्यैरधिकार्थवचने इति सूत्रे भवन्तः एतद्वार्तिकं द्रष्टुं शक्नुवन्ति अस्तु एतावानेव विशेषः एतत् सूत्रे वर्तते एवञ्च तत्र नेन् सिद्धबध्नातिषु इति सूत्रं समाप्तिम् एति इतः परम् अस्माभिः अग्रिमं सूत्रमस्ति पठनीयम् अग्रिमं सूत्रं किं वर्तते तत् पश्यामः स्थे च भाषायाम् इत्यस्ति सूत्रस्य पदच्छेदं पश्यामः स्थे इति सप्तमी विभक्तेः एकवचनं भवति च इति अव्ययपदं भवति भाषायाम् इत्यपि सप्तमी विभक्तेः एकवचनम् एव भवति तत्र नेन् सिद्धबध्नातिषु च इत्यतः न इत्यनुवर्तते तेन ज्ञायते अत्रापि अलुकः निषेधः एव वक्ष्यते हलदन्तात् सप्तम्याः संज्ञायाम् इत्यस्मात् सूत्रात् सप्तम्याः इत्यनुवर्तते अलूत्तरपदे इति अधिकारः अस्त्येव तर्हि इदं सूत्रार्थं प्रति गन्तव्यं व्याख्यात्रा अत्र सूत्रे कश्चन अन्यः विशिष्टः विचारः उच्यमानः वर्तते तं विचारं तु वयं पश्चात् पश्यामः आदौ अत्र विद्यमानानाम् उदाहरणानां रूपसिद्धिं कुर्मः समीचीनं सूत्रार्थं ततः अपि पूर्वं पश्यामः किमुक्तं सप्तम्याः अलुक्न नाम शेषपूर्णेन सूत्रं व्याख्याति सूत्रं व्याचष्टे किं स्थे च नाम स्थे परतः एवं खलु स्थ इति शब्दः अकारान्तः यदा परतः भवति तदा सप्तम्याः अलुक् न भवति इत्युच्यते किमुदाहरणं समस्थः इति अस्ति उदाहरणं समीचीनं कथं तस्य रूपसिद्धिः कर्तव्या इति चेत्
समे तिष्ठति यः सः समस्थः, समत्वे वा यः तिष्ठति सः समस्थः इति भवति। समीचीनम्। अस्य उदाहरणस्य विस्तरेण रूपसिद्धिः अग्रिमे पाठे वक्ष्यते, अग्रिमे पाठे वयं द्रक्ष्यामः। अतः अद्यतनपाठः अत्रैव उपसंह्रियते। इदं सूत्रं प्रचलद्वर्तते, अग्रे द्रक्ष्यामः। मङ्गलं। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।